अद्य दिने महान् अवसरः एकप्रकारेण सर्वे जानन्ति अद्य अनन्तपद्मनाभचतुर्दशी महापर्वम् द्वितीयं तु ज्येष्ठभ्राता गंगाधरशास्त्री महोदयस्य 55 जयन्ती उत्सवः तृतीयं तु गतमासे श्रावणत्रयोदशी आरभ्य अद्य पर्यन्तं ऋक्संहिता पारायणम् अहं कृतवान् तत् अद्यदिने एव सम्पन्नम् इतोपि अद्य आरभ्य अथर्वसंहिता पारायणमपि अहं कर्तुं सङ्कल्पितवान् एतत् कारणेषु महान् अवसरः ह्यः सायङ्काले अहं नरेन्द्रकाप्पि गुरुजी अहं प्रार्थितवान् ऋग्वेदे नवममण्डले पवमान सूक्तमस्ति महान् पवित्रतम सूक्तं तत् शिवविष्णवैक्यं प्रदर्शयति वा न वा अथवा तत्र इतोपि यथा गंगा सर्वे जीवकर्म पापक्षयं कुर्वति तथैव पवमान सोमसूक्तमपि शुद्धीकरणं करोति तत्र समानान्तरम् अस्ति वा तद्वत् वयं चिन्तयामः न वा इति तत् विषये किञ्चित् वक्तव्यमिति ते तैः झटिति अङ्गीकुर्वन्तः अतः अद्य विषयम् उपन्यासं तद्विषयोपरि कार्यक्रमे प्रथमतया वेदपठनं तदनन्तरम् अनुग्रहभाषणं तदनन्तरं यदि समयम् अस्ति चेत् प्रश्नोत्तरमालिका अपि अस्तु गुरुवर्य अतो देव कृपया ओम श्री गुरुभ्यो नमः हरि ओम ओम अतो ओ देवा वन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या इदं विष्णुर्विचक्रमे त्रेधा निदधे पदम् त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्मान् धारयन् विष्णो कर्माणि पश्यते दयतो व्रतानि पस्पशे इन्द्रस्य सखा तद्विष्णो दा पश्यन्ति सूरयाः दिवि इव चक्षुराततम् तद्विप्रासो तन्यवो जाग्रवांसः समिन्धते विष्णोर्यत्परमं पदम् ओम वदतु गुरुवर्य आरभामः अस्तु अस्तु गणेशाय नमस्तुभ्यं हेरम्बायैकदन्तिने स्वानन्दवासिने नित्यं ब्रह्मणस्पतये नमस्ते शारदे देवी काश्मीरपुरवासिनी त्वामहं प्रार्थये नित्यं विद्यादानं च देहि मे गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं साक्षान्मूलप्रमाणाय विष्णोरमिततेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः वेदशिवः शिवो वेदः वेदाध्यायी सदाशिवः तस्मात् सर्वप्रयत्नेन वेदमेव सदा पठेत् ओम सर्वेभ्यः नमस्कारः। अद्य
भाद्रपद शुक्ल चतुर्दशी अनंत चतुर्दशी इति नाम्ना सुप्रसिद्धा। भद्रं पदं प्रयच्छति इति भाद्रपदः। तत्र भद्रं श्रोतव्यं भद्रं द्रष्टव्यम् इति वयं शान्ति मंत्रे वेद मंत्रे पठामः, भद्रं कर्णेभिः इत्यादि। तादृशे अस्मिन् मासे श्रावणानन्तरं श्रवणस्य अयं श्रावणः, श्रवण नक्षत्रम् इति लौकिकाः वदेयुः, किञ्च श्रावणस्य श्रवणं नवविधासु भक्तिषु प्रथमा भक्तिः। तर्हि श्रवणस्य मासः, आदौ श्रवणम् अनन्तरं भद्रपदस्य प्राप्तिः। एवं वर्ष ऋतौ सन्यासिनः एकत्र भवन्ति, जनकल्याणार्थं शास्त्रादीन् श्रावयन्ति, तेन जनाः भद्रं पदं प्राप्नुवन्ति। तादृशी अस्माकं संस्कृतिः, सम्प्रदायः, परम्परा। तत् पूर्णिमान्तमास विधानेन श्वः एव भाद्रपदस्य समाप्तिः। अमान्तमास विधानेन इतोपि एकः पक्षः अवशिष्यते। अस्तु, तदस्मिन् भाद्रपदे मासे एते धर्मशीलाः वेदे कृतबुद्धयः दर्भावंशीयाः भ्रातरः अभिनन्दनीयाः अनुकरणीयाश्च। तेषाम् अग्रजः श्रीमान् गंगाधरः उत्तमः जनः, दैववशात् अकस्मात् तस्य आयुः समाप्तं। सः भद्रं पदं प्राप्तवान्। अद्य तस्य महात्मनः जन्मदिनम्। अद्य एव अस्मत् पितृचरणानाम् अपि जन्मदिनम्। अनन्तव्रतस्य महिमानं सर्वे जानन्ति, बहवः आचरन्ति च। दिने पुण्यपुरुषाणां स्मरणम् अत्यन्तं क्षेमाय, धर्माय, ज्ञानाय च इति धिया गंगाधरस्य अनुजः ब्रह्मश्रीः सांबशिवः इच्छति इति अयं कार्यक्रमः इदानीं जायमानः अस्ति। अस्मिन् कार्यक्रमे ये उपस्थिताः श्रोतारः बान्धवाः, सर्वेषां धन्यवादाः, प्रणामाः। दर्भा वंशस्थानां या
वेदे श्रद्धा धर्मे रतिः ततश्च धर्मानुष्ठान विषये यादृशः आग्रहः सर्वे जानन्ति। एवं विधानि उत्तमानि वैदिक ग्रहाणि आदर्शानि लोके अत्यन्तं न्यूनानि सन्ति। तत्र वेदस्य धर्मस्य सदाचारस्य च महत्वं सूक्ष्मतत्वं निरन्तरं चिन्तनीयं। सकृत् अभ्यासेन सकृत् चिन्तनेन पूर्णं न भवति। यथा समुद्रः गम्भीरः अपारः अक्षोभ्यः एवमेव वेदः धर्मश्च। अतः अनेन निमित्तेन वेदार्थचिन्तनं तद्वारा धर्मबोधः कर्तव्यबोधः भवतु इति धिया वयम् अग्रे सरामः। प्रास्ताविके महोदयः स्पष्टं सूचितवान्। शिवस्य विष्णोः भेदं बहवः वदन्ति, मनसि कुर्वन्ति च, किञ्च तत् सर्वथा अनुचितम् अस्थानं। यतोहि ईश्वरः एकः एव भवितुमर्हति, न तु द्वौ। वेदः एव तस्मिन् विषये स्पष्टतया प्रमाणं भवति। एक एवाग्निर्बहुधा समिद्धः एकस्तूर्यो विश्वमनुप्रभूतः एकैवोषाः सर्वमिदं विभाति एकं वा इदं विबभूव सर्वम्। एकं सर्वं विबभूव तदेव दीर्घतमाः अपि एकं सत् विप्रा बहुधा वदन्ति तत्रापि दर्शयति। नामरूपात्मकः भेदः व्यवस्था कारणेन गुणकारणेन च सुव्यवस्थितः पुराणेषु शास्त्रेषु वर्णितः। किञ्च तत्त्वमेकमेव हृदयम् एकमेव इति स्मार्तेषु दृढः विश्वासः अनुष्ठानं तेषां मनसि नास्ति। कीदृशोऽपि भेदः ईषदपि न्यूनाधिका बुद्धिः। किञ्च केचन आगमान् वा आचार्यवाक्यानि वा प्रमाणीकृत्य प्रवर्तन्ते, तेषां मनसि एवं भेदः भवति। तथैव ये अज्ञानिनः केवलं कथाः एव शृण्वन्ति, शास्त्राणि न पठन्ति, वेदसूक्ष्मं न जानन्ति, तेषां मनसि सन्देहाः भवन्ति, किं तत्त्वम्। अतः तत्त्वचिन्तने प्रवृत्तिः स्वाभाविकी। आदौ तावत् सोमशब्दः, यतोहि ऋग्वेदस्य असंख्यातेषु वैशिष्ट्येषु इदं मुख्यं वैशिष्ट्यमस्ति यत् एकं सम्पूर्णं मण्डलं केवलं देवता प्रधानं
स च देवः सोमः तस्य च पवमानः इति गुणः। अत एव भगवान् कात्यायनः सर्वानुक्रमे स्पष्टं वदति नवमं मण्डलं पावमानं सौम्यम्। सोमदेवताकम् इदं मण्डलं पवमानः इति सोमस्य एव गुणविशेषः। यद्यपि पवमानशब्दस्य नैके अर्थाः प्रसिद्धाः तथापि पवयति पावयति पूतः अस्ति पूतं करोति एते अर्थाः एव सोमशब्दस्य पवमानशब्दस्य अत्र मुख्यतया सन्ति। तद्गुणविशिष्टः सोमः। सोमः कः इत्युक्तौ तत्र यथा वयं शिवतत्त्वं पश्यामः तत्र रुद्राध्याये नमः सोमाय च अत्र सोमशब्दः प्रयुक्तः। तथैव स्तोत्रेषु अपि यत्र अष्टमूर्तिः शिवः इति वदन्ति तत्र सोमः इति शिवस्य मूर्तिः अथवा उमया सहितः सोमः एवं व्याख्ययापि सोमः नाम शिवः। यदि वयं स्थानं नाम पश्यामः तर्हि 12 ज्योतिर्लिङ्गेषु प्रथमं लिङ्गं सोमनाथ इति सौराष्ट्रे सोमनाथम्। तदपि भगवत्पूज्यपादाः शङ्कराचार्याः स्तोत्रमाध्यमेन बोधितवन्तः दर्शितवन्तः। 12 ज्योतिर्लिङ्ग आराधनादिकं प्रारब्धवन्तः इत्यपि वक्तुं शक्यते। यदि सोमशब्दः विष्णुपक्षे कथम् इति चिन्तयन्ति तर्हि तत्र भगवद्गीतायां 15 अध्याये भगवान् श्रीकृष्णः अर्जुनं प्रति स्पष्टं वदति यत्र कथं सः ईश्वरः जगत् पालयति जगद्रूपः कथम् अस्ति तत्र वदति। गाम् आविश्य च भूतानि धारयामि अहम् ओजसा पुष्णामि च ओषधीः सर्वाः सोमो भूत्वा रसात्मकः। अनन्तरम् अग्रे वदति अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। एतयोः द्वयोः श्लोकयोः यदि संक्षेपेण तात्पर्यं स्वीकुर्मः तर्हि एतत् सिद्ध्यति अग्निशोमात्मकं सर्वं जगत् स्थावरजङ्गमम्। स्थावरजङ्गमात्मकं सर्वं जगत् अग्निशोमयोः भिन्नं न। द्वौ एव पदार्थौ, एकः अग्निः अपरः सोमः। सामान्य बुद्ध्या यदि पश्यामः तर्हि आहारः नाम सोमः, आहारग्रहीता नाम अग्निः।
विशेषः प्रत्येकं पदार्थः सोमः अपि अस्ति, प्रत्येकं पदार्थः अग्निः अपि अस्ति। भक्षकत्वेन सर्वे अग्निरूपाः, भक्ष्यत्वेन सर्वे सोमरूपाः। प्रत्येकं पदार्थः, प्रत्येकः जीवः भक्ष्यं भवत्येव, कालस्य वा व्याघ्रस्य वा सर्पस्य वा। प्रत्येकं जीवः भक्षकः अपि अस्त्येव। सः अन्नं खादति, कश्चन जलाहारः भवति, कश्चन वायवाहारः भवति, कश्चन रूपाहारः स्यात्, कश्चन मांसाहारः स्यात्। किञ्च प्रत्येकं जीवः भक्षकः, प्रत्येकं जीवः भक्ष्यम्। एतदेव उपनिषत्सु अन्नम् अन्नादः एवं द्वयं प्रदर्श्य दर्शितमस्ति। एतद्द्वयमपि भगवतः रूपमेव इति स्पष्टं प्रतिपादितम्। वेदे अपि पश्यामश्चेत् अग्निः रुद्ररूपः, सोमश्च रुद्ररूपः, अग्निः विष्णुस्वरूपः, सोमश्च विष्णुस्वरूपः। एवं अग्निम् अपि सोममपि अन्नत्वेन अन्नादत्वेन, भक्ष्यत्वेन भक्षकत्वेन यतः सर्वत्र निरूपितमस्ति, स्पष्टम् अनुभवे नित्यजीवने अस्ति, अतः द्वयोः भिन्नं किमपि नास्ति इति स्पष्टं भवति। पुनश्च तत्र अन्नम् अन्नः अन्यः पदार्थः, अन्नादः अन्यः पदार्थः एतदपि नास्ति इति स्पष्टमेव भवति। एकः एव पदार्थः, सः एव क्वचित् अन्नरूपेण दृश्यते, क्वचित् अन्नादत्वेन दृश्यते। द्वयमपि एकत्रैव अस्ति। तेन एकः एव ईश्वरः, यः सर्वजगन्मयः इत्यत्र न भवेत् सन्देहः। अनेन सोमः एव शिवः, सोमः एव विष्णुः इति स्पष्टं भवति। ततश्च तौ द्वौ अभिन्नौ इत्यपि स्पष्टं भवति। अत्रैव यतोहि पवमानसोममण्डलस्य आधारेण अथवा वैशिष्ट्यं, तद्वारा अस्य विषयस्य प्रतिपादनम् इत्यादि अंशाः अपेक्षिताः। अतः आदौ निवेदयामि यत् पवमानसोममण्डलं प्रायः 1100 ऋगात्मकम्। तत्र च पूर्वार्धः उत्तरार्धः इति स्पष्टतया दृश्यते। तच्च भगवान् कात्यायनः सर्वानुक्रमे सूचयति। जागतमूर्ध्वं प्रागुशनसः, यद्वयं पवमानम् इति पठामः लोके प्रसिद्धमस्ति। यत्र 62 संख्याकानि सूक्तानि, यत्र च गायत्री छन्दसः एव प्राधान्यं, यत्र च 10,100 ऋचः, तन्नाम पवमानम्। तत्र च मध्ये फलश्रवणम् अपि भवति इति, अत्रैव पवमानं समाप्तम् इति सामान्यानां भावः।
स्वादिष्ठया मदिष्ठया इतः आरभ्य क्षीरं सर्पिर्मधूदकम् एतावत्पर्यन्तं 10,000 ऋचः सन्ति। तेषां विशेषानुष्ठानं तत्र परिशिष्टे तथैव ऋग्वेदानादिषु स्पष्टतया निरूपितमपि अस्ति। दशोत्तराण्यर्चांश्चैव पावमानि शतानि षट् एतज्जूहं जपेन मन्त्रं घोरमृत्युभयं हरेत् इति परिशिष्टे तत्र यदि पश्यामः अन्तर्गतमन्त्रे तर्हि अन्तिमं ऋग्द्वयं पावमानीर्यो अध्येति ऋषिभिः संहृतं रसं सर्वं सपूतमश्नाति स्वदितं मातरिश्वनः अन्ते यः पावमानीरध्येति ऋषिभिः संहृतं रसं तस्मै सरस्वती दुहे क्षीरं सर्पिर्मधूदकम्। अनेन अत्र पवमानं समाप्तम् इति सामान्यतया चिन्तयन्ति। किञ्च एषः पवमानस्य पूर्वार्धः न तु सम्पूर्णं पवमानम्। जागतमूर्ध्वं प्राकुशनसः नवमं मण्डलं पावमानं सौम्यम् इति स्पष्टोक्तत्वात् प्रदेवमच्छा मधुमन्दमिन्दवः इतः आरभ्य इन्द्रायेन्दो परिस्रव एतावत्पर्यन्तं 400 ऋचः अग्रे प्रधानतः जगति छन्दसि सन्ति। तावत्पर्यन्तं मिलित्वा सर्वं पवमानमण्डलमेव इति शास्त्रतत्त्वम्। अग्निष्टोमादि यज्ञेषु सोमः नाम औषधीनां राजा। औषधिसूक्ते औषधयः संवदन्ते सोमेन सह राज्ञा राज्ञा सोमेन सह वदन्ते इत्यत्र वेदः एव सोमः नाम औषधीनां राजा इति स्पष्टतया निरूपितत्वात् अग्निष्टोमादिषु सोमं राजानम् इति मत्वा तस्य स्वागतीकरणार्थम् आतिथ्येष्टिः इत्यपि भवति। आतिथ्येष्टि प्रकरणे एव नैके विशेषाः ऐतरेय ब्राह्मणे प्रतिपादिताः सन्ति। प्रथमे अध्याये स च वनस्पतिरूपः सोमः। तत्र होमद्रव्यं भवति रसः। तर्हि वनस्पतिरूपः यः सोमः तस्य रसनिष्पादनं ततः रसग्रहणम् इदम् एकं विशिष्टं कार्यं। प्रातः सवनात् प्रागेव प्रातर्नुवाकात् परं सोमाभिषवः अवश्यं विधेयः इति अग्निष्टोम प्रक्रियायां वयं पश्यामः। तत्र सोमाभिषवे ग्रावस्तुत् इति एकः ऋत्विक् भवति। सः सोम किं वदामः तस्य पीडनं करोति। तस्मिन् समये अच्छावाकः अन्ये होत्रगणीयाः ऋत्विजः सोमस्तुतिं पठन्ति। तत्र एते मन्त्राः मुख्यतया नियुक्ताः सन्ति। स च सोमः कस्मै अर्पणीयः? तर्हि इन्द्राय पातवे पानाय। परमेश्वरः प्रीतः भवेत्, सन्तुष्टः भवेत्, तृप्तः भवेत्। तदर्थं पृथिव्यां यत् उत्तमं द्रव्यं नाम सोमः सः तस्मै समर्पणीयः।
तदर्थं वयम् अस्य पीडनेन तस्मात् रसं स्वीकुर्मः, एषः भावः। स च सोमः कीदृशः तर्हि स्वादिष्ठया मदिष्ठया सः स्वादिष्ठः अस्ति, सः मदिष्ठः अस्ति। नाम अत्यन्तं तस्य स्वादुत्वमस्ति, तस्य आनन्दवर्धकत्वं। मदिष्ठया इति पदेन उत्साहवर्धकः, आनन्दजनकः। सोमरसपानेन उत्साहो वर्धते, आनन्दः जायते। अन्यच्च मनुष्यलोके अत्युत्तमं सुखं, तद्विषये वयम् अग्निष्टोमप्रकरणे एव फलमपि पश्यामः। स्वर्गकामः सोमेन यजेत, स च स्वर्गः मरणानन्तरं सिद्ध्यति। किञ्च इह किं सिद्ध्यति तर्हि अपाम सोमम् अमृता अभूम अगन्मज्योतिः अविदाम देवान्, एवं प्रकारेण वेदः एव वदति। नाम सोमपानेन अत्यन्तम् आनन्दभरिताः ऋत्विक्सहिताः यजमान बन्धुजनाः सर्वे नृत्यन्ति। वयं सोमपानं कृतवन्तः। यतोहि सोमपानं सामान्यतया कर्तुम् अवकाशः न भवति। तस्य तादृशं भक्ष्यत्वं वा आहारत्वेन स्वीकारो वा नास्ति। केवलं यज्ञे भगवते समर्प्य यज्ञशेषरूपेण तस्य सेवनम् एव शास्त्रे प्रतिपादितं। स च यज्ञः यः जन्मना कर्मणा संस्कारैः सम्यक्तया संस्कृतः, सः एव तत्र अधिकारी योग्यः। यः वेदं पठित्वा वेदार्थं ज्ञात्वा वैदिकानि गर्भाधान प्रभृति सर्वाणि कर्माणि सम्यक् आचरति, वैदिकं जीवनं यापयति, सः एव तत्र यजमानो भवितुमर्हति। अस्तु, एवं प्रकारेण तर्हि तस्मिन् सन्दर्भे सोमाभिषवे एते मन्त्राः ऋत्विग्भिः पठ्यन्ते इति मन्त्राणां विनियोगविषये। सामान्यतः यत्र वयं कर्मसु शुद्धिं काम इच्छामः, सर्वं शुद्धं भवेत्। यथा लौकिके अपवित्रः पवित्रो वा इत्यादि पुण्डरीकाक्षः पुनातु पुण्डरीकाक्ष इति भगवन्नाम कथनेन सर्वं पूतं भवति इति भावयामः। तस्मिन् प्रसंगे गंगाजलेन वा पंचगव्यैर्वा सुपूजितेन कलशोदकेन वा मार्जनं कुर्मः, प्रोक्षणं कुर्मः पदार्थानां। तत्र एते मन्त्राः हवमानमन्त्राः अवश्यं पठनीयाः इति यज्ञीयप्रक्रियायां सर्वत्र दृश्यते। तथैव अनुष्ठीयन्ते च पंडिताः। तत्र मुख्यतः चतुर्ऋगात्मकं तरत्सम्बन्धी इति एकं लघुसूक्तं, तत्सूक्तं मुख्यतया विनियुज्यते। तरत्सम्बन्धी धावति धारासुतस्यान्धसः तरत्सम्बन्धी धावति, उस्रावेदवसूनां मर्तस्य वेव्यवसः तरत्सम्बन्धी धावति, हस्रयोः पुरुषञ्जोरा सहस्राणि दद्महे तरत्सम्बन्धी धावति, आययोः त्रिंशतन्दना सहस्राणि च दद्महे तरत्सम्बन्धी धावति। अनेन